अहं भवतः समीपं गतः हिमवृष्टिभिः निहारैः च मम हृदयं विदारयन्ति वेनाद्वारा मम मार्गः कठिनः दीर्घः भयङ्करः च आसीत् परन्तु मम विचारेषु केवल भवतः उज्ज्वलविशेषता तव दृष्टि ज्योतिकिरण इव अन्धकारे तव स्मितं सूर्यस्य प्रभा ज्योतिः इव अस्ति मम विश्वासः आसीत् अग्रे अस्मान् सुखं प्रतीक्षते यत्र विरहाः न सन्ति यत्र विरहाः न सन्ति यत्र सर्वथा शोक नास्ति परन्तु दुष्टवायुः मधुरं स्वप्नं दूरीकृतवान् त्वनिवृत्तः मम अन्तः यत्किमपि निवसति स्म तत्सर्वं सहसा जगच्छून्यं निर्वर्णम् उदासीनं जातम् परन्तु अहं भवप्रेम्णः सौन्दर्यस्य विश्वासं वा कदापि न त्यक्तवान् कदापि न त्यक्त्वा अहं त्वां परमं प्रेम करोमि सर्वाधिना इव यथा पतंग मोमत्ती ज्वाला प्रकाशं प्रति उड्डीयमानवधार्थं सज्ज एतावत् बाल्यतया यत् मम हृदये सदा पाल्यते समीपं नास्ति चेदपि मम सुन्दरं मृतं प्रेम